గోవింద దామోదర స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. उत्थाय गौप्योपररात्रभागे स्मृत्वा यशोदासुतबालकेलिं गायन्ति प्रोच्चैरथि मन्थयन्त्यो गोविन्द दामोदर माधवेति। जग्दोधदत्तो नवनीतपिण्डो गृहे यशोदा विचिकित्सयन्ती उवाच सत्यं वद हे मुरारे गोविन्द दामोदर माधवेति। अभ्यर्च्य गेहं युवतिः प्रवृद्ध हे प्रेम प्रवाहा दधि निर्ममन्थ गायन्ति गोप्योऽथ सखी समेता गोविन्द दामोदर माधवेति। क्वचित् प्रभाते दधि पूर्णपात्रे निक्षिप्य मन्थं युवती मुकुन्दम् आलोक्य गानं विविधं करोति गोविन्द दामोदर माधवेति। क्रीडापरं भोजनमज्जनार्थं हितैषिणी स्त्रीतनुजं यशोदा आजूहवत् प्रेम परिप्लुताक्षी गोविन्द दामोदर माधवेति। सुखं शयनं निलये च विष्णुं देवर्षिमुख्या मुनयः प्रपन्नाः तेनाच्युते तन्मयतां व्रजन्ति गोविन्द दामोदर माधवेति। विहाय निद्राम् अरुणोदये च विधाय कृत्यानि च विप्रमुख्याः वेदावसाने प्रपठन्ति नित्यं गोविन्द दामोदर माधवेति। वृन्दावने गोपगणस्य गोप्यो विलोक्य गोविन्द वियोगखिन्नाम् राधां जगुः साश्रुविलोचनाभ्यां गोविन्द दामोदर माधवेति। प्रभातसञ्चारगतानुगावस्तद्रक्षणार्थं तनयं यशोदा प्राबोधयत् पाणितलेन मन्दं गोविन्द दामोदर माधवेति। प्रवालशोभा इव दीर्घकेशा वाताम्बुपर्णासन पूतदेहाः मूले तरूणां मुनयः पठन्ति गोविन्द दामोदर माधवेति। एवं ब्रुवाणा विरहातुराभृशं व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जां रुरुदुः स्म सुस्वरं गोविन्द दामोदर माधवेति। गोपी कदाचिन्मणिपञ्जरस्थं सुखं वचो वाचयितुं प्रवृत्ता आनन्दकन्दव्रजचन्द्रकृष्ण गोविन्द दामोदर माधवेति। गोवत्सबालैः शिशुकाकपक्षं बध्नन्तम् अम्भोजदलायताक्षम् उवाच माता चिबुकं गृहीत्वा गोविन्द दामोदर माधवेति। प्रभातकाले वरवल्लवौघा गोरक्षणार्थं धृतवेत्रदण्डाः आकारयाम् असुरनन्त आकारयामासुः अनन्तमाद्यं गोविन्द दामोदर माधवेति।
जलाशये काळीयमर्दनाय यदा कदम्बाधप तन्मुरारिः जलाशये काळीयमर्दनाय यदा तपतन्मुरारिः गोपाङ्गना शुक्रुसुरेत्य गोपा गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति।